श्रौत्रार्हन्ति जणैर्पुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते णिच् प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे आदौ तावत् रलो विबुधाद्धलादेः संश्च इति सूत्रगतः कश्चन विशेषः पठितः। नाम विगतपाठे एव अस्य सूत्रस्य यद्यपि आरम्भः जातः आसीत्, तत्र इदुपधस्य हलादेः रलन्तस्य नैव उदुपधस्य एव हलादेः रलन्तस्य रुचि इति धातोः तत्र इटः पक्षे रूपाणि दृष्टानि अस्माभिः। रुरोचिषते इत्यादि रूपाणि उक्तानि सर्वाण्यपि। तदनन्तरम् इदुपधस्य लिलिखिषति लिलेखिषति इति विकल्पोपेतानि रूपाणि उक्तानि। ततः प्रत्युदाहरणानि दृष्टानि। आदौ रलः किं दिदे विशति इति। दिवधातोः रलन्तत्वं न भवति, अतः प्रकृते नाम सेट् सन् किद्वद्भावं न प्राप्नोति इति। ततः नाम वा किद्वद्भावं न प्राप्नोति इति। ततः विबुधादिति किं विवर्तिषते। अत्र वृत्तधातोः व्युपधत्वं नास्ति, अतः सूत्रेण यदुक्तं तत् अत्र न प्रवर्तते, नाम किद्वद्भावः। हलादेः किम् एषिषति। ईषधातुः रलन्तोऽपि अस्ति, इदुपधोऽपि अस्ति, परन्तु हलादिर्नास्ति, अतः अत्र सनः कित्वं न भवति। किञ्च तत्र एषिषति इत्यत्र पूर्वं पठितस्य ज्ञापकस्य सामान्यज्ञापकत्वं नाम सामान्यपेक्षत्वात् अत्रापि निर्वाहः कृतः। तेन ज्ञापकेन सः विषयः स्मारितः यत् इह नित्यमपि द्वित्वं गुणं बाधते, उपधाकार्यं हि द्वित्वात् प्रबलम् ओणेर्दित्करणस्य सामान्यापेक्षज्ञापकत्वात् इत्युक्तम्। ततः अग्रे सूत्रम् अस्माभिः आरब्धम्। सनिवन्तर्दभ्रश्च दम्भुश्रीस्वयूर्णुभरज्ञपि सनाम् इति। अस्य सूत्रस्य अर्थः तत्र दृष्टः यत् इवन्तेभ्यः ऋधादिभ्यश्च सनः इड्वा स्यात् इति। तत्र ऋधादयः तु सन्ति एव। इवन्तस्य तत्र अस्माभिः उदाहरणं धातुद्वयमादाय रूपाणि साधितानि। दुद्यूषति इति दिदे विशति इति च। तत्र दुद्यूषति इत्येतस्मिन् विषये उक्तम् इडभावे हलन्ताच्च इति कित्वं छोः षूडनुनासिके इति वस्य ऊट् यणद्वित्वं दुद्यूषति इति रूपं सिद्ध्यति। ततः पक्षे दिदे विशति इति रूपमपि भवति इति तत्र उक्तम्। नाम इटः पक्षे इदं रूपं भवति। ततः सुस्यूषति सिसेविषति इत्यत्र तु तत्र उक्तं नाम स्तौतिर्ण्योरेव षण्यभ्यासात् इति वक्ष्यमाणनियमान् नशः। नाम नियमः अग्रे वक्ष्यते, तेन नियमेन प्रकृते षत्वं न भवति। स्थादिष्वभ्यासेन चाभ्यासस्य इत्यनेन प्राप्तं षत्वम् अत्र न भवति इति। तदेव अत्र सुस्यूषति इत्यादीनि सर्वाणि अपि रूपाणि अस्माभिः गते पाठे उक्तानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। इवन्तेभ्य इत्यादि इवन्तस्य दिवधातोरुदाहरिष्यन्नाः इडभावे इति वस्येति। वकारस्येत्यर्थः यणिति दकारात् इकारस्य इति शेषः द्वित्वमिति। द्यु इत्यस्य
इति शेषः द्युद्यूषति अध्यनगमां सनि इत्यीर्घः। अस्यां पङ्क्तौ अस्माभिः परिष्कारः अपि उक्तः। नाम द्यू इत्यस्येति दुद्यूषति तत्र अध्यनगमां सनि दीर्घः इत्यादि नाम तत्र द्यु इति न भवति, ऊढः तत्र द्यू इति लभ्यते। अतः अध्यनगमां सनि इत्यस्य अपेक्षैव नास्ति, अतः एषा पङ्क्तिः परिष्करणीया इति अस्माभिः तत्र उक्तं। तदनन्तरम् इटपक्षे आह दिदे विशतीति जरादित्वान्नसनः कित्वं ततो नोट् किन्तु लघुपदगुण इति भावः इवन्तस्योदाहरणान्तरं सिविधातोः सुस्यूषतीति वक्ष्यते। तत्र द्वितीयस्य षत्वमाशङ्क्याः स्तौतिन्योरेव सुस्यूषतीति सिवधातोः सनि इडभावे द्युद्यूषतीति वद्रूपम् इटपक्षे आह सिसे विशतिः इति। एतावत्पर्यन्तः अयं व्याख्याभागः अस्माभिः गते पाठे पठितः। अयमस्मत्क्रमे सप्तमः पाठः सन्प्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे सन्प्रकरणस्यास्य अष्टमः पाठः आरब्धो भवति। अत्र अग्रे सूत्रं पठनीयमस्ति। तस्य सूत्रस्य अवतरणिकां कथयन् व्याख्याता कथयति। ऋधधातोः सनि ईर्त्सति इति रूपं वक्ष्यन्नाह। ईर्त्स्यति इति अग्रे वक्ष्यते। वस्तुतः ततः अपि पूर्वम् आपधातोः ईप्सति इत्यपि वक्ष्यते। अतः ईर्त्सति इति तु वक्ष्यत एव, परन्तु ईप्सति इत्यपि वक्ष्यते। अतः तत्र ईप्सति इति वक्ष्यमाणे रूपे अपि वयम् अवधानं कुर्मः। अस्तु, सूत्रमादौ पठामः। आप्न्यप्युर्दहामीत् इत्यस्ति। तत्र सूत्रे द्वे पदे स्तः। आप्न्यप्रधां ततश्च ईत्। प्रथमं पदं षष्ठ्यन्तं भवति। तत्र विग्रहः इत्थञ्ज्ञेयः। आप् च ज्ञपिश्च ऋध च। आप्न्यप्रधः तेषाम् आप्न्यप्रधां। सम्यक्। साधौ सनीति इति व्याख्याता कथ्यते। मूलसूत्रार्थः कृतः खलु। नाम येषाम् अचः, येषां नाम अत्र परिगणितानां धातूनां, येषाम् अचः ईत् स्यात् साधौ सनि। एवं खलु। कथं साधौ सनि नाम अयं सनि इति अर्थः कुतः लभ्यते इति चेत् कथयति। सनि मीमा घूराभः लभ व्याख्याता। समग्रं सूत्रं सनि मीमा घूरबलभ शगपदपदाम च इस् इत्यतः सनि इति अच इति चानुवर्तते। सस्यार्धधातुके इत्यतः सि इत्यनुवृत्तं सनो विशेषणं तदादिविधिरिति भावः। अतः साधौ सनि इति अर्थः तदादिविधिना प्रकृते लभ्यते। सकारादौ सनि इति। अतः तत्र इदमेकं कार्यं मनसः एकस्मिन् कोणे स्थापनीयम् उच्यमानानां प्रयोगाणां रूपसिद्ध्यर्थम्। अग्रे अत्र कार्यान्तरम् उच्यते, सूत्रं पठ्यते। अत्र लोपोऽभ्यासस्य इत्यस्ति। अत्र इति अव्ययपदं भवति। लोपः इति प्रथमान्तं भवति। अभ्यासस्य इति षष्ठ्यन्तं भवति। वयम् अस्य सूत्रस्य बहुषु प्रकरणेषु अन्येषां सूत्राणां पठनसन्दर्भे अनुवृत्तिप्रसङ्गे श्रवणं कृतवन्तः स्मः। कौमुद्यां
सूत्रं तु अधुना अस्माभिः पठ्यमानमस्ति। व्याख्याता कथयति सनिमीमाघुरबलभ इति आज्ञप्रधामीत् इति दम्भ इच्च इति मुचो कर्मकस्य गुणो वा इति पूर्वसूत्रचतुष्टयविहितकार्यम् अत्र इत्यनेन परामृश्यते। तदाह नाम तदेव सनिमीमाघुरबलभ इति इत्यतः आरभ्य सूत्रचतुष्टयं वर्तते। तत्सूत्रचतुष्टयेन यद् विधीयते कार्यं तत् कार्यं प्रकृतसूत्रे अत्र इति शब्देन उच्यते। तदाह किं कथयति व्याख्याता सनिमीमेत्यारभ्येति मूले पश्यन्तु सनिमीमा इत्यारभ्य यदुक्तं तत्र अभ्यासस्य लोपः स्यात् इति सूत्रार्थः। कथयति सूत्रचतुष्टयकार्ये कृते सति इत्यर्थः। तर्हि तत् सूत्रचतुष्टयेन किमुच्यते इति चेत् तद्विषये नाम तत्र ईषद्दृष्टिपातः भवतु, स्पष्टता भवति इति। तत्र सनिमीमाघुरबलभः इत्यनेन उच्यते नाम सनि प्रत्यये सकारादौ परतः मीमा घूरबलभ शकपदपद एतेषाम् अङ्गानाम् अचः स्थाने इस् इति आदेशः भवति। समीचीनं। तत्र तत्रैव आज्ञबृधामीत् इत्यपि अस्ति। तेन किमुच्यते तत्तु सूत्रमधुनैव पठितम् अस्माभिः। येषाम् अचः ईत् स्यात् साधु सनि एवं किल। ततः अग्रे दम्भ इच्छा तेन किमुच्यते दम्भेः अचः इकारादेशः भवति इत् इति आदेशः भवति। पुनः चकारग्रहणसामर्थ्यात् तत्र ईत् इति अपि आदेशः भवति सकारादौ सनिपरे। ततः सूत्रं वर्तते मुचो कर्मकस्य गुणो वा इति। तेन किमुच्यते चेत् अकर्मकस्य मुचधातोः गुणः वा भवति विकल्पेन भवति कदा सादौ सनि सकारादौ सनि परतः इति एते विषयाः एतत् सूत्र एतत् चतुस्सूत्रे उच्यन्ते। तत्र एकं सूत्रं प्रकृते सद्यः एव पठितम् आज्ञप्रधामीत् इति। तर्हि सनिमीमा इत्यारभ्य यदुक्तं तत्र अभ्यासस्य लोपः स्यात् इत्युच्यते। तत्र आज्ञप्रधामीत् इत्यत्र प्रथमतया यः धातुः पठितः आप् इति तद्धातुं पुरस्कृत्य मूले रूपं कथयन्नस्ति ग्रन्थकारः। किम् ईप्सति इति कथयति आप् धातोः सनि आप्लुव्याप्तौ इति अस्ति खलु धातुः। अतः सनिपरतः आप्तुम् इच्छति इत्येतस्मिन् अर्थे सन् धातोः कर्मणः समानकृतकादिच्छायां वा इत्यनेन आप् धातोः सनि आकारस्य इत्वे एवं खलु। केन वस्तुतः आकारस्य इत्वं न भवेत् खलु ईत्वं भवेत् खलु। केन आज्ञप्रधामीत् तेन इत्वं न विधीयते ईत्वं विधीयते इत्येवं किल। अतः भवतां पाठः यदि सम्यक् तर्हि क्लेशो नास्ति। मम सविधे तु अत्र पाठः ह्रस्व इकाररूपेण दृश्यमानः वर्तते तत्र दीर्घः एव भवतु। अस्तु तर्हि का स्थितिः जाता ईप् स कथयति अजादेर्द्वितीयस्य इति प्स इत्यस्य द्वित्वे ईप्स प्स अभ्यासलोपिति भावः एवं खलु। केन अत्र लोपोऽभ्यासस्य एवं खलु। अभ्यासः तर्हि नाम प्रथमप्स इति अभ्यासः भवति पूर्वोऽभ्यासः इत्यनेन तस्य लोपः भवति। किम् अवशिष्यते इ प्स इति सन्नन्तः अत्र धातुः सिद्धो भवति एवं किल।
अस्य ईप्स् इत्येतस्य एव लटि प्रथमपुरुषे एकवचने ईप्सति इति प्रयोगः भवति, सः मूले दृश्यते। अत्र रूपाणि वदामः। तर्हि ईप्सति इत्यस्य कः अर्थः ज्ञातः? आप्तुम् इच्छति। आप्तुं नाम तदेव प्रा उपसर्गः योज्यते, प्राप्तुम् इच्छति, प्रेप्स्यति इति भविष्यति। आप्तुम् इच्छति नाम व्याप्तुम् इच्छति, ईप्सति इति। तर्हि ईप्सति, ईप्सतः, ईप्सन्ति, ईप्ससि, ईप्सत्थः, ईप्सतः, ईप्सामि, ईप्सावः, ईप्सामः। लिटि ईप्साञ्चकार, ईप्साञ्चक्रतुः, ईप्साञ्चक्रुः, ईप्साञ्चकर्थ, ईप्साञ्चक्रतुः, ईप्साञ्चक्र। ईप्साञ्चकार, ईप्साञ्चकर, ईप्साञ्चकृव, ईप्साञ्चकृम। स्वादिगणस्थः अयं धातुः भवति इत्यपि वयं स्मरेम। भुवि लिटि ईप्सां बभूव, ईप्सां बभूवतुः, ईप्सां बभूवुः, ईप्सां बभूविव, ईप्सां बभूवथुः, ईप्सां बभूव। ईप्सां बभूव, ईप्सां बभूविव, ईप्सां बभूविम। असिलिटि ईप्सामास, ईप्सामासतुः, ईप्सामासुः, ईप्सामासिथ, ईप्सामासथुः, ईप्सामास। ईप्सामास, ईप्सामासिव, ईप्सामासिम। लुटि ईप्सिता, ईप्सितारौ, ईप्सितारः, ईप्सितासि, ईप्सितास्थः, ईप्सितास्थः। ईप्सितास्मि, ईप्सितास्वः, ईप्सितास्मः। लृटि ईप्सिष्यति, ईप्सिष्यतः, ईप्सिष्यन्ति, ईप्सिष्यसि, ईप्सिष्यथः, ईप्सिष्यथ। ईप्सिष्यामि, ईप्सिष्यावः, ईप्सिष्यामः। लोटि ईप्सतु, ईप्सतात्, ईप्सताम्, ईप्सन्तु, ईप्स, ईप्सतात्, ईप्सतम्, ईप्सत, ईप्सानि, ईप्साव, ईप्साम। लङि तु आडजादीनाम् आटश्च इति कार्यद्वयं स्मर्तव्यम्। ऐप्सत्, ऐप्सताम्, ऐप्सन्, ऐप्सः, ऐप्सतम्, ऐप्सत, ऐप्सम्, ऐप्साव, ऐप्साम। विधिलिङि ईप्सेत्, ईप्सेताम्, ईप्सेयुः, ईप्सेः, ईप्सेतम्, ईप्सेत, ईप्सेयम्, ईप्सेव, ईप्सेम। आशीर्लिङि ईप्स्यात्, ईप्स्यास्ताम्, ईप्स्यासुः, ईप्स्याः, ईप्स्यास्तम्, ईप्स्यास्त, ईप्स्यासम्, ईप्स्यास्व, ईप्स्यास्म। लुङि ऐप्सीत्, ऐप्सिष्टाम्, ऐप्सिषुः, ऐप्सीः, ऐप्सिष्टम्, ऐप्सिष्ट, ऐप्सिषम्, ऐप्सिष्व, ऐप्सिष्म। लृङि ऐप्सिष्यत्, ऐप्सिष्यताम्, ऐप्सिष्यन्, ऐप्सिष्यः, ऐप्सिष्यतम्, ऐप्सिष्यत, ऐप्सिष्यम्, ऐप्सिष्याव, ऐप्सिष्याम इति। तदेव व्याख्याता अत्र रुधधातोः सनि ईत्सति इति रूपं वक्षन्नाः इति, नाम आपधातुं विहाय, यतोहि अग्रे तु ईप्सति इति रूपं खलु दीयमानमस्ति, तद्विहाय रुधधातोः आदौ सङ्कीर्तनं कुतः कृतम् इति चेत् वयम् अस्माकं मुख्यधारा काचित् अन्यैव अस्ति। का सनीवन्तर्धभ्रस्जदम्भु शुश्रू यूर्णभर्जमिसनाम् इति। तत्र इवन्तानाम् अनन्तरं रुधादयः खलु सन्ति सनः इड् विकल्प चर्चा वेलायाम्। अतः तत्र अग्रिमः रुधधातुः अस्ति, अतः मुख्याधारा तु अत्र सा अस्ति। परन्तु मध्ये आप् इत्यत्रापि तानि कार्याणि सर्वाणि वर्तन्ते एव, नाम आप्निं प्रधामि तत्र अत्र लोपोऽभ्यासस्य इति, अतः तदपि उदाहरणमत्र प्रदत्तम्। इदानीम् अग्रे रुद्धधातोः विषये कथयति। अर्धितुमिच्छति मूले पश्यन्तु। रुद्धवृद्धौ धातुः, रुध्नोति इत्यादीनि रूपाणि तत्र स्वादिगणे अस्माभिः पठितानि। तत्र अर्धितुम् इच्छति इति विग्रहे कथयति। रपरत्वमिति नाम ऋधेः सनि, ऋध स इडभावे, नाम यस्मिन् पक्षे सनिवन्तर्ध इत्यादिना इट् न भवति, ऋकारस्य ईत्वे एवं खलु रपरत्वम् इत्यर्थः। ईतुङ्केन आज्ञं प्रदधामीत् इत्यनेन मानव। तर्हि ईर् ध स, ईर्ध स इति आयाति खलु, ततः कथयति चर्तुम् इति। कथयति ईर्ध स इति स्थिते धस्य चर्त्वे केन खरिचैत्यनेन ईर्त् स नन्द्रासंयोगादेः इति रेफं वर्जयित्वा अजादेर्द्वितीयस्य इति त्स इत्यस्य द्वित्वे ईर्त्स त्स, सम्यक्
अभ्यासस्य लोपः केन अत्र लोपोऽभ्यासस्य नाम प्रथम स इति शब्दस्य लोपः तर्हि ईर् स इत्येव अवशिष्यते एवं खलु ईर्त्स इति अस्ति अग्रे किं कथयति व्याख्याता ईत्स इति सन्नन्तात् ईत्सति इत्यादीनि रूपाणि वक्ष्यामः ततः पूर्वम् अत्र कः विशेषः उच्यमानः अस्ति तं विशेषं पश्यामः कथयति पूर्वत्रा सिद्धीयम अद्वित्वे एवं खलु नाम न द्वित्वे द्वित्वे पूर्वत्रा सिद्धीयमिति न प्रवर्तते एवं खलु कथयति इति वचनात् चर्त्वे कृते द्वित्वम् इति बोध्यम् नाम चर्त्वात् परमेव प्रकृते द्वित्वं भवति इति भावः एवं किल अग्रे किं कथयति पश्यामः इट्पक्षे आहा अस्तु तद् अग्रे आदौ अत्र वयम् इडभावपक्षे यद्रूपं मूले दृश्यते ईप्सति तदीयानि नाम तद्रूपाणि तानि रूपाणि अत्र कथयामः तत्र लटि ईप्सति ईप्सतः ईप्सन्ति ईप्ससि ईप्सथः ईप्सथ ईप्सामि ईप्सावः ईप्सामः लिटि ईर्त्साञ्चकार ईर्त्साञ्चक्रतुः ईर्त्साञ्चक्रुः ईर्त्साञ्चकर्थ ईर्त्साञ्चक्रतुः ईर्त्साञ्चक्र ईर्त्साञ्चकार ईर्त्साञ्चक्रुव ईर्त्साञ्चक्रुम भूलिटि ईर्त्सां बभूव ईर्त्सां बभूवतुः ईर्त्सां बभूवुः ईर्त्सां बभूविथ ईर्त्सां बभूवतुः ईर्त्सां बभूव ईर्त्सां बभूव ईर्त्सां बभूविव ईर्त्सां बभूविम असिलिटि ईर्त्सामास ईर्त्सामासतुः ईर्त्सामासुः ईर्त्सामासिथ ईर्त्सामासतुः ईर्त्सामास ईर्त्सामास ईर्त्सामासिव ईर्त्सामासिम लुटि तत्र ईर्त्सिता ईर्त्सितारौ ईर्त्सितारः ईर्त्सितासि ईर्त्सितास्थः ईर्त्सितास्थ ईर्त्सितास्मि ईर्त्सितास्वः ईर्त्सितास्मः लृटि ईर्त्सिष्यति ईर्त्सिष्यतः ईर्त्सिष्यन्ति ईर्त्सिष्यसि ईर्त्सिष्यथः ईर्त्सिष्यथ ईर्त्सिष्यामि ईर्त्सिष्यावः ईर्त्सिष्यामः लोटि ईर्त्सतु ईर्त्सतात् ईर्त्सताम् ईर्त्सन्तु ईर्त्स ईर्त्सतात् ईर्त्सतम् ईर्त्सता ईर्त्सानि ईर्त्साव ईर्त्साम लङि ऐर्त्सत् ऐर्त्सताम् ऐर्त्सन् ऐर्त्सः ऐर्त्स्तम् ऐर्त्स्ता ऐर्त्सम् ऐर्त्साव ऐर्त्साम विधिनिः ईर्त्सेत् ईर्त्सेताम् ईर्त्सेयुः ईर्त्सेः ईर्त्सेतम् ईर्त्सेत ईर्त्सेयम् ईर्त्सेव ईर्त्सेम आशीर्णिः ईर्त्स्यात् ईर्त्स्यास्ताम् ईर्त्स्यासुः ईर्त्स्याः ईर्त्स्यास्तम् ईर्त्स्यास्ता ईर्त्स्यासम् ईर्त्स्यासम् ईर्त्स्यास्व ईर्त्स्यास्म लुङि ऐर्त्सीत् ऐर्त्सिष्टाम् ऐर्त्सिषुः ऐर्त्सीः ऐर्त्सिष्टम् ऐर्त्सिष्ट ऐर्त्सिषम् ऐर्त्सिष्व ऐर्त्सिष्म लृङि ऐर्त्सिष्यत् ऐर्त्सिष्यताम् ऐर्त्सिष्यन् ऐर्त्सिष्यः ऐर्त्सिष्यतम् ऐर्त्सिष्यत ऐर्त्सिष्यम् ऐर्त्सिष्यावः ऐर्त्सिष्याव ऐर्त्सिष्याम इति इमानि रूपाणि भान्ति ततः अग्रे कथयति अर्दिधिषति व्याख्याता कथयति इट् पक्षे आह नाम सनिवन्तर्ध इत्यादिना यस्मिन् पक्षे इट् भवति वा इट् इति खलु उक्तं सनः कथयति सनः सादित्वाभावात् ईत्वा भावे नाम आज्ञं प्रदहामि इति तेन नीत्वं न भवति तद्न भवति चेत् अत्र लोपोऽभ्यासस्य इत्यस्यापि प्रसङ्गः न भवति एवं किल
अतः कथयति सनः सादित्वाभावात् ईत्वाभावे गुणे एवं खलु अर् स रपरत्वेन तदेव गुणे सति रपरत्वं भवति अर् स नैव अर्ध स ऋद्ध इति धातुः खलु अतः कथयति व्याख्यात अर्ध इ स इति स्थिते धिस इत्यस्य द्वित्वम् इति भावः एवं खलु यतोहि द्वितीयः एकात् समुदायः अत्र ग्राह्यः तर्हि का स्थितिः जायते अर् धिस् धिस् अ अर् धि धिस् अ नाम सनः अ ततः अभ्यासकार्यं हलादिशेषः जष्ट्वादिकम् अर्दिधिस् अर्दिधिस षत्वे अर्दिधिषा इति धातुः तत्र सिद्धो भवति। अस्य रूपाणि वदामः। तत्र लटि अर्दिधिषति अर्दिधिषतः अर्दिधिषन्ति अर्दिधिषसि अर्दिधिषत्थः अर्दिधिषथ अर्दिधिषामि अर्दिधिषावः अर्दिधिषामः इति लिटि अर्दिधिषाञ्चकार अर्दिधिषाञ्चक्रतुः अर्दिधिषाञ्चक्रुः अर्दिधिषाञ्चकर्थ अर्दिधिषाञ्चक्रतुः अर्दिधिषाञ्चक्र अर्दिधिषाञ्चकार अर्दिधिषाञ्चकर अर्दिधिषाञ्चक्रुव अर्दिधिषाञ्चक्रुम भुविलिटि अर्दिधिषां बभूव अर्दिधिषां बभूवतुः अर्दिधिषां बभूवुः अर्दिधिषां बभूविथ अर्दिधिषां बभूवथुः अर्दिधिषां बभूव अर्दिधिषां बभूव अर्दिधिषां बभूविव अर्दिधिषां बभूविम असिलिटि अर्दिधिषामास अर्दिधिषामासतुः अर्दिधिषामासुः अर्दिधिषामासिथ अर्दिधिषामासथुः अर्दिधिषामास अर्दिधिषामास अर्दिधिषामासिव अर्दिधिषामासिम लुटि अर्दिधिषिता अर्दिधिषितारौ अर्दिधिषितारः अर्दिधिषितासि अर्दिधिषितास्थः अर्दिधिषितास्था अर्दिधिषितास्मि अर्दिधिषितास्वः अर्दिधिषितास्मः लृडि अर्दिधिशिष्यति अर्दिधिशिष्यतः अर्दिधिशिष्यन्ति अर्दिधिशिष्यसि अर्दिधिशिष्यथः अर्दिधिशिष्यथ अर्दिधिशिष्यामि अर्दिधिशिष्यावः अर्दिधिशिष्यामः लोटि अर्दिधिषतु अर्दिधिषतात् अर्दिधिषताम् अर्दिधिषन्तु अर्दिधिषतात् अर्दिधिषा अर्दिधिषतात् अर्दिधिषतम् अर्दिधिषत अर्दिधिषाणि अर्दिधिषाव अर्दिधिषाम लङि लङादिषु तदेव नाम लङि लुङि लृङि च आडजादिनाम आटश्च आर्दिधिषत् आर्दिधिषताम् आर्दिधिषन् आर्दिधिषः आर्दिधिषतम् आर्दिधिषत आर्दिधिषम् आर्दिधिषाव आर्दिधिषाम विधिलिङि अर्दिधिषेत् अर्दिधिषेताम् अर्दिधिषेयुः अर्दिधिषेः अर्दिधिषेतम् अर्दिधिषेत अर्दिधिषेयम् अर्दिधिषेव अर्दिधिषेम आशीर्लिङि अर्दिधिष्यात् अर्दिधिष्यास्ताम् अर्दिधिष्यासुः अर्दिधिष्याः अर्दिधिष्यास्तम् अर्दिधिष्यास्त अर्दिधिष्यासम् अर्दिधिष्यास्व अर्दिधिष्यास्म लुङि आर्दिधिषीत् आर्दिधिशिष्टाम् आर्दिधिशिशुः आर्दिधिषीः आर्दिधिशिष्टम् आर्दिधिशिष्ट आर्दिधिषम् आर्दिधिशिषम् आर्दिधिशिष्व आर्दिधिशिष्म लृङि आर्दिधिष्यत् आर्दिधिशिष्यत् आर्दिधिशिष्यताम् आर्दिधिशिष्यम् आर्दिधिशिष्यः आर्दिधिशिष्यतम् आर्दिधिशिष्यत आर्दिधिशिष्यम् आर्दिधिशिष्याव आर्दिधिशिष्याम इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे धातुः भवति नाम यद्धातोः विषये रूपाणि उच्यमानानि सन्ति सः भ्रस्ज धातुः गृहीतः
तत्र तुदादिगणे अयं धातुः पठितः आसीत्। भृज्यति भृज्यतः भृज्यन्ति इत्यादीनि रूपाणि आसन् तत्र। कथयति भ्रस्ज धातोः सनः इति भ्रस्ज स तदेव तत्र सनीवन्तर्धभ्रस्ज इडविकल्पविधायकसूत्रे अग्रिमः भ्रस्ज धातुः अस्ति। अस्तु तर्हि भ्रस्ज धातोः इटि सनः इटि नाम सन् भवति इट् भवति इटः पक्षे विकल्पेन खलु भवति। अतः आदौ तत्र कथयति इटि भ्रस्जोरोपधयोरमन्यरस्याम् इति रमागमाभावे आहा किं बिभृज्जिषति एवं खलु। तत्र भ्रश्च इसा इति भवति खलु। तर्हि रमागमः यस्मिन् भावे यस्मिन् पक्षे न भवति तस्मिन् पक्षे इदं बिभृज्जिषति इति रूपम् उच्यमानं वर्तते एवं खलु। तत्र भ्रश्च इसा इत्यवस्थायां जकारः यः वर्तते तस्य श्चुत्वं भवति। तदेव व्याख्याता कथयति सस्य श्चुत्वेन शः नैव भ्रस्ज इत्यत्र यः सकारः वर्तते तस्य श्चुत्वेन शकारः भवति। का स्थितिः लभ्यते? भ्रश् ज इसा शस्य जष्ट्वेन जकारः जलाञ्जर्जसि भ्रज ज इसा एवं खलु। तर्हि भ्रजिज् इसा इति जकारद्वयोपेतं रूपम् अत्र लभ्यते धातुः। कथयति ङिदभावात् गृहीज्या इति सम्प्रसारणं न एवं खलु। यतोहि इडागमः कृतः वर्तते अतः मानव अतः भ्रज्ज इस इत्यवस्थायां धातोः द्वित्वं क्षन्तव्यं भ्रज्ज इस इत्यवस्थायां द्वित्वं भ्रज् भ्रज्ज इस हलादिशेषः भ्रज्ज इस तदेव झलान् क्षन्तव्यः तत्र अभ्यासे चर्चा जष्टुं भवति। बभ्रज्ज इस अभ्यासस्य इत्थं बिभ्रज्ज इस षत्वं सनः सकारस्य बिभ्रज्जिषा इति धातुः सिद्धः भवति। अस्य रमागमाभावे बिभ्रज्जिष इति धातोः रूपाणि वदामः। तत्र अपि च उभयपदी अयं धातुः भवति इति कृत्वा सन्नन्तादपि उभयपदित्वम् एव अत्र भजते। अतः लटि परस्मैपदपक्षे तत्र बिभ्रज्जिषति बिभ्रज्जिषतः बिभ्रज्जिषन्ति एवं खलु। तत्र धातुः एवं भ्रज्ज इति खलु धातुः लब्धः अस्माकं सविधे। अस्तु यतोहि रमागमोऽपि अस्ति सोऽपि स्मर्तव्यः। अस्तु आं तर्हि मध्यमपुरुषे लटि बिभ्रज्जिषसि बिभ्रज्जिषथः बिभ्रज्जिषथ बिभ्रज्जिषामि बिभ्रज्जिषावः बिभ्रज्जिषामः। लृटि बिभ्रज्जिष्यते नैव क्षन्तव्यः आत्मनेपदपक्षे लटि बिभ्रज्जिषते बिभ्रज्जिषेते बिभ्रज्जिषन्ते बिभ्रज्जिषे नैव बिभ्रज्जिषसे बिभ्रज्जिषेथे बिभ्रज्जिषध्वे बिभ्रज्जिषे बिभ्रज्जिषावहे बिभ्रज्जिषामहे। तत्र लिटि परस्मैपदपक्षे बिभ्रज्जिषान् चकार बिभ्रज्जिषान् चक्रतुः बिभ्रज्जिषान् चक्रुः बिभ्रज्जिषान् चकर्थ बिभ्रज्जिषान् चक्रतुः बिभ्रज्जिषान् चक्र बिभ्रज्जिषान् चकार बिभ्रज्जिषान् चकर बिभ्रज्जिषान् चक्रुः बिभ्रज्जिषान् चक्रम। भुविलिटि बिभ्रज्जिषां बभूव बिभ्रज्जिषां बभूवतुः बिभ्रज्जिषां बभूवुः बिभ्रज्जिषां बभूविथ बिभ्रज्जिषां बभूवथुः बिभ्रज्जिषां बभूव बिभ्रज्जिषां बभूव बिभ्रज्जिषां बभूविव बिभ्रज्जिषां बभूविम।
असिलिटि। बिभ्रज्यषामासा बिभ्रज्यषामासतुः बिभ्रज्यषामासुः बिभ्रज्यषामासिथ बिभ्रज्यषामासतुः बिभ्रज्यषामास बिभ्रज्यषामास बिभ्रज्यषामासिव बिभ्रज्यषामासिम। ततः आत्मनेपदपक्षे बिभ्रज्यषाञ्चक्रे बिभ्रज्यषाञ्चक्राते बिभ्रज्यषाञ्चक्रिरे बिभ्रज्यषाञ्चकृषे बिभ्रज्यषाञ्चक्राथे बिभ्रज्यषाञ्चकृड्भे बिभ्रज्यषाञ्चक्रे बिभ्रज्यषाञ्चकृभे बिभ्रज्यषाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे बिभ्रज्यिषिता बिभ्रज्यिषितारौ बिभ्रज्यिषितारः बिभ्रज्यिषितासि बिभ्रज्यिषितास्थः बिभ्रज्यिषितास्थ बिभ्रज्यिषितास्मि बिभ्रज्यिषितास्वः बिभ्रज्यिषितास्मः। आत्मनेपदपक्षे बिभ्रज्यिषितासे बिभ्रज्यिषितासाथे बिभ्रज्यिषिताद्भे बिभ्रज्यिषिताहे बिभ्रज्यिषितास्वहे बिभ्रज्यिषितास्महे। लृटि परस्मैपदपक्षे बिभ्रज्यिषिष्यति बिभ्रज्यिषिष्यतः बिभ्रज्यिषिष्यन्ति बिभ्रज्यिषिष्यसि बिभ्रज्यिषिष्यथः बिभ्रज्यिषिष्यथ बिभ्रज्यिषिष्यामि बिभ्रज्यिषिष्यावः बिभ्रज्यिषिष्यामः। आत्मनेपदपक्षे बिभ्रज्यिषिष्यते बिभ्रज्यिषिष्येते बिभ्रज्यिषिष्यन्ते बिभ्रज्यिषिष्यसे बिभ्रज्यिषिष्येथे बिभ्रज्यिषिष्यध्वे बिभ्रज्यिषिष्ये बिभ्रज्यिषिष्यावहे बिभ्रज्यिषिष्यामहे। लोटि परस्मैपदपक्षे बिभ्रज्यिषतु बिभ्रज्यिषतात् बिभ्रज्यिषतां बिभ्रज्यिषन्तु बिभ्रज्यिषा बिभ्रज्यिषतात् बिभ्रज्यिषतं बिभ्रज्यिषता बिभ्रज्यिषाणि बिभ्रज्यिषाव बिभ्रज्यिषाम। आत्मनेपदपक्षे बिभ्रज्यिषतां बिभ्रज्यिषेतां बिभ्रज्यिषन्तां बिभ्रज्यिषस्व बिभ्रज्यिषेथां बिभ्रज्यिषध्वं बिभ्रज्यिषै बिभ्रज्यिषावहै बिभ्रज्यिषामहै। ततः लङि परस्मैपदपक्षे क्षन्तव्यः अबिभ्रज्यिषत् क्षन्तव्यः अबिभ्रज्यिषत् अबिभ्रज्यिषताम् अबिभ्रज्यिषन् अबिभ्रज्यिषः अबिभ्रज्यिषतम् अबिभ्रज्यिषत अबिभ्रज्यिषम् अबिभ्रज्यिषाव अबिभ्रज्यिषाम। आत्मनेपदपक्षे अबिभ्रज्यिषत अबिभ्रज्यिषेताम् अबिभ्रज्यिषन्त अबिभ्रज्यिषथाः अबिभ्रज्यिषेथाम् अबिभ्रज्यिषध्वम् अबिभ्रज्यिषे अबिभ्रज्यिषावहि अबिभ्रज्यिषामहि। विधिनी परस्मैपदपक्षे बिभ्रज्यिषेत् बिभ्रज्यिषेतां बिभ्रज्यिषेयुः बिभ्रज्यिषेः बिभ्रज्यिषेतं बिभ्रज्यिषेत बिभ्रज्यिषेयं बिभ्रज्यिषेव बिभ्रज्यिषेम। आत्मनेपदपक्षे बिभ्रज्यिषेत बिभ्रज्यिषेतां बिभ्रज्यिषेयातां बिभ्रज्यिषेरन् बिभ्रज्यिषेथाः बिभ्रज्यिषेयाथां बिभ्रज्यिषेध्वं बिभ्रज्यिषेय बिभ्रज्यिषेवहि बिभ्रज्यिषेमहि इति विधिनी। आशीलिङ्गि परस्मैपदपक्षे बिभ्रज्यिष्या बिभ्रज्यिष्यास्तां बिभ्रज्यिष्यासुः बिभ्रज्यिष्याः बिभ्रज्यिष्यास्तं बिभ्रज्यिष्यास्त बिभ्रज्यिष्यासं बिभ्रज्यिष्यास्व बिभ्रज्यिष्यास्म। आत्मनेपदपक्षे बिभ्रज्यिशिशीष्ट बिभ्रज्यिशिशीयास्तां बिभ्रज्यिशिशीरन् बिभ्रज्यिशिशीष्ठाः बिभ्रज्यिशिशीयास्थां बिभ्रज्यिशिशीध्वं बिभ्रज्यिशिशीय बिभ्रज्यिशिशीवहि बिभ्रज्यिशिशीमहि। लुङि परस्मैपदपक्षे अबिभ्रज्यिषीत् अबिभ्रज्यिषीत् अबिभ्रज्यिशीष्टाम् अबिभ्रज्यिशिशुः अबिभ्रज्यिषीः अबिभ्रज्यिशिशिष्टम् अबिभ्रज्यिशिशिष्ट अबिभ्रज्यिशिष्यम् अबिभ्रज्यिशिष्यम् अबिभ्रज्यिशिशिष्व अबिभ्रज्यिशिशिष्म। आत्मनेपदपक्षे
अभिभ्रज्जिशिष्टा अभिभ्रज्जिशिषाताम् अभिभ्रज्जिशिषत अभिभ्रज्जिशिष्ठाः अभिभ्रज्जिशिषाताम् अभिभ्रज्जिषिड्ध्वम् अभिभ्रज्जिशिषि अभिभ्रज्जिशिष्वहि अभिभ्रज्जिशिष्महि। लृञि परस्मैपदपक्षे अभिभ्रज्जिशिष्यत् अभिभ्रज्जिशिष्यताम् अभिभ्रज्जिशिष्यम् नैव अभिभ्रज्जिशिष्यन् अभिभ्रज्जिशिष्यः अभिभ्रज्जिशिष्यतम् अभिभ्रज्जिशिष्यत अभिभ्रज्जिशिष्यम् अभिभ्रज्जिशिष्याव अभिभ्रज्जिशिष्याम। आत्मनेपदपक्षे अभिभ्रज्जिशिष्यता अभिभ्रज्जिशिष्येताम् अभिभ्रज्जिशिष्यन्त अभिभ्रज्जिशिष्यथाः अभिभ्रज्जिशिष्येताम् अभिभ्रज्जिशिष्यध्वम् अभिभ्रज्जिशिष्ये अभिभ्रज्जिशिष्यावहि अभिभ्रज्जिशिष्यामहि इति इमानि रूपाणि रमागमाभावे उक्तानि। अग्रे मूले तत्र बिभर्जिषति इति रूपं दृश्यते खलु। एवं खलु तत्र इटः पक्षे एव इदम् उच्यमानम् अस्ति। इटः पक्षे अपि रमः कारणात् विकल्पः उपपन्नः अस्ति। बिभर्जिषति कथिति इति रमागमपक्षे भ्रस्ज इस इति स्थिते अकाराद् उपरि सकारात् प्राक् रेफागमे भकारात् रेफस्य सकारस्य च निवृत्तौ भर्ज इस इति स्थिते भर्ज इत्यस्य द्वित्वे हलादिशेषे अभ्यासस्य इत्वे जष्ट्वे सनः षत्वे च रूपम्। समीचीनम्। बिभर्जिषति सम्यक्। तत्र बिभ्रज्जिषति इत्यस्य प्रक्रिया सम्यक्तया बुद्धौ अस्ति चेत् अत्र तु रमः एव अतिरिक्तता भवति, किञ्च ईषदेव प्रक्रियाभेदः भवति। अन्यत् सर्वं स्पष्टं व्याख्यात्रा उक्तमेव। इतोपि अधिका स्पष्टा अपेक्षिता चेत् प्रक्रियां विलिख्य पठेम। अस्तु। तत्र रमः पक्षे लटि परस्मैपदपक्षे च बिभर्जिषति बिभर्जिषतः बिभर्जिषन्ति बिभर्जिषसि बिभर्जिषथः बिभर्जिषथ बिभर्जिषामि बिभर्जिषावः बिभर्जिषामः। आत्मनेपदपक्षे बिभर्जिषते बिभर्जिषेते बिभर्जिषन्ते बिभर्जिषसे बिभर्जिषेथे बिभर्जिषध्वे बिभर्जिषे बिभर्जिषावहे बिभर्जिषामहे। लिटि परस्मैपदपक्षे बिभर्जिषाञ्चकार बिभर्जिषाञ्चक्रतुः बिभर्जिषाञ्चक्रुः बिभर्जिषाञ्चकर्थ बिभर्जिषाञ्चक्रतुः बिभर्जिषाञ्चक्र बिभर्जिषाञ्चकार बिभर्जिषाञ्चकर बिभर्जिषाञ्चकृव बिभर्जिषाञ्चकृव। भुविलिटि बिभर्जिषां बभूव बिभर्जिषां बभूवतुः बिभर्जिषां बभूवुः बिभर्जिषां बभूविथ बिभर्जिषां बभूवथुः बिभर्जिषां बभूव बिभर्जिषां बभूव बिभर्जिषां बभूविव बिभर्जिषां बभूविम। असिलिटि बिभर्जिषामास बिभर्जिषामासतुः बिभर्जिषामासुः बिभर्जिषामासिथ बिभर्जिषामासथुः बिभर्जिषामास बिभर्जिषामास बिभर्जिषामासिव बिभर्जिषामासिम। लिटि आत्मनेपदे बिभर्जिषाञ्चक्रे बिभर्जिषाञ्चक्राते बिभर्जिषाञ्चक्रिरे बिभर्जिषाञ्चकृषे बिभर्जिषाञ्चक्राथे बिभर्जिषाञ्चकृड्वे बिभर्जिषाञ्चक्रे बिभर्जिषाञ्चकृवहे बिभर्जिषाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे बिभर्जिषिता बिभर्जिषितारौ बिभर्जिषितारः बिभर्जिषितासि बिभर्जिषितास्थः बिभर्जिषितास्थ बिभर्जिषितास्मि बिभर्जिषितास्वः बिभर्जिषितास्मः। आत्मनेपदपक्षे बिभर्जिषितासे क्षन्तव्यं बिभर्जिषिता बिभर्जिषितारौ बिभर्जिषितारः बिभर्जिषितासे बिभर्जिषितासाथे बिभर्जिषिताध्वे बिभर्जिषिताहे बिभर्जिषितास्वहे बिभर्जिषितास्महे। ततः लृटि परस्मैपदपक्षे बिभर्जिषिष्यति बिभर्जिषिष्यतः बिभर्जिषिष्यन्ति बिभर्जिषिष्यसि बिभर्जिषिष्यथः बिभर्जिषिष्यथ बिभर्जिषिष्यामि बिभर्जिषिष्यावः बिभर्जिषिष्यामः।
आत्मनेपदपक्षे विभर्जिशिष्यते विभर्जिशिष्येते विभर्जिशिष्यन्ते विभर्जिशिष्यसे विभर्जिशिष्येथे विभर्जिशिष्यध्वे विभर्जिशिष्ये विभर्जिशिष्यावहे विभर्जिशिष्यामहे। लोटि परस्मैपदपक्षे बिभर्जिषतु बिभर्जिषतात् बिभर्जिषतां बिभर्जिषन्तु बिभर्जिष बिभर्जिषतात् बिभर्जिषतं बिभर्जिषता बिभर्जिषाणि बिभर्जिषाव बिभर्जिषाम। आत्मनेपदपक्षे बिभर्जिषतां बिभर्जिषेतां बिभर्जिषन्तां बिभर्जिषस्व बिभर्जिषेथां बिभर्जिषध्वं बिभर्जिषै बिभर्जिषावहै बिभर्जिषामहै। लृङि परस्मैपदपक्षे क्षन्तव्यः लङ् अस्ति अग्रे लङः परस्मैपदपक्षे अबिभर्जिषत् अबिभर्जिषताम् अबिभर्जिषन् अबिभर्जिषः अबिभर्जिषतम् अबिभर्जिषता अबिभर्जिषम् अबिभर्जिषाव अबिभर्जिषाम। आत्मनेपदपक्षे अबिभर्जिषता अबिभर्जिषेताम् अबिभर्जिषन्त अबिभर्जिषथाः अबिभर्जिषेथाम् अबिभर्जिषध्वम् अबिभर्जिषे अबिभर्जिषावहि अबिभर्जिषामहि। ततः विधिलिङ्गि परस्मैपदपक्षे बिभर्जिषेत् बिभर्जिषेतां बिभर्जिषेयुः बिभर्जिषेः बिभर्जिषेतं बिभर्जिषेत बिभर्जिषेयं बिभर्जिषेव बिभर्जिषेम। आत्मनेपदपक्षे बिभर्जिषेता बिभर्जिषेयातां बिभर्जिषेरन् बिभर्जिषेथाः बिभर्जिषेयाथां बिभर्जिषेध्वं बिभर्जिषेय बिभर्जिषेवहि बिभर्जिषेमहि। ततः आशीर्लिङ्गि बिभर्जिष्यात् बिभर्जिष्यास्तां बिभर्जिष्यासुः बिभर्जिष्याः बिभर्जिष्यास्तं बिभर्जिष्यास्ता बिभर्जिष्यासं बिभर्जिष्यास्व बिभर्जिष्यास्म। आत्मनेपदपक्षे बिभर्जिशीशीष्ट बिभर्जिशीशीयास्तां बिभर्जिशीशीरन् बिभर्जिशीशीष्ठाः बिभर्जिशीशीयास्थां बिभर्जिशीशीढ्वं बिभर्जिशीशीय बिभर्जिशीशीवहि बिभर्जिशीशीमहि। ततः लुङि परस्मैपदपक्षे अबिभर्जिषीत् अबिभर्जिशिष्टाम् अबिभर्जिशिशुः अबिभर्जिषीः अबिभर्जिशिष्टम् अबिभर्जिशिष्टा अबिभर्जिशिषम् अबिभर्जिशिष्व अबिभर्जिशिष्म। आत्मनेपदपक्षे अबिभर्जिशिष्टा अबिभर्जिशिषाताम् अबिभर्जिशिषता अबिभर्जिशिष्ठाः अबिभर्जिशिषाथाम् अबिभर्जिशिढ्वम् अबिभर्जिशिषि अबिभर्जिशिष्वहि अबिभर्जिशिष्महि। लृङि परस्मैपदपक्षे अबिभर्जिशिष्यत् अबिभर्जिशिष्यताम् अबिभर्जिशिष्यन् अबिभर्जिशिष्यः अबिभर्जिशिष्यतम् अबिभर्जिशिष्यता अबिभर्जिशिष्यम् अबिभर्जिशिष्याव अबिभर्जिशिष्याम। आत्मनेपदपक्षे अबिभर्जिशिष्यता अबिभर्जिशिष्येताम् अबिभर्जिशिष्यन्त अबिभर्जिशिष्यथाः अबिभर्जिशिष्येथाम् अबिभर्जिशिष्यध्वम् अबिभर्जिशिष्ये अबिभर्जिशिष्यावहि अबिभर्जिशिष्यामहि इति। इमानि तत्र सनिमन्तर्दभ्रज इत्यनेन सूत्रेण विहितस्य इटः पक्षे रूपाणि भवन्ति। समीचीनम्। अग्रे कथयति तदेवं व्याख्याता कथयति तदेवम् इट्पक्षे रमागमतदभावाभ्यां रूपद्वयम्। एवं खलु। अग्रे कथयति बिभ्रक्षति तदनन्तरं बिभर्क्षति कथयति बिभ्रक्षति कथयति इडभावे रमागमभावे च रूपं जस्य कुत्वं सस्य श्रः। एवं खलु। अतः बिभ्रक्षति बिभ्रक्षतः बिभ्रक्षन्ति बिभ्रक्षसि बिभ्रक्षतः बिभ्रक्षतः बिभ्रक्षामि बिभ्रक्षावः बिभ्रक्षामः इति लटि परस्मैपदे। आत्मनेपदे बिभ्रक्षते बिभ्रक्षेते बिभ्रक्षन्ते बिभ्रक्षसे बिभ्रक्षेथे बिभ्रक्षध्वे बिभ्रक्षे बिभ्रक्षावहे बिभ्रक्षामहे। लिटि परस्मैपदपक्षे बिभ्रक्षान् चकार बिभ्रक्षान् चक्रतुः बिभ्रक्षान् चक्रुः बिभ्रक्षान् चकर्थ बिभ्रक्षान् चक्रतुः बिभ्रक्षान् चक्र बिभ्रक्षान् चकार बिभ्रक्षान् चक्र बिभ्रक्षान् चक्रुव बिभ्रक्षान् चक्रुव भुविलिटि।
बिभ्रक्षां बभूव बिभ्रक्षां बभूवतुः बिभ्रक्षां बभूवुः बिभ्रक्षां बभूविथ बिभ्रक्षां बभूवतुः बिभ्रक्षां बभूव बिभ्रक्षां बभूव बिभ्रक्षां बभूविव बिभ्रक्षां बभूविम असिलिटि बिभ्रक्षामासा बिभ्रक्षामासतुः बिभ्रक्षामासुः बिभ्रक्षामासिथ बिभ्रक्षामासतुः बिभ्रक्षामास बिभ्रक्षामास बिभ्रक्षामासिव बिभ्रक्षामासिम ततः तत्र लिटि आत्मनेपदपक्षे बिभ्रक्षाञ्चक्रे बिभ्रक्षाञ्चक्राते बिभ्रक्षाञ्चक्रिरे बिभ्रक्षाञ्चक्रिषे बिभ्रक्षाञ्चक्राते बिभ्रक्षाञ्चक्रिड्वे बिभ्रक्षाञ्चक्रे बिभ्रक्षाञ्चक्रिवहे बिभ्रक्षाञ्चक्रिमहे लुटि परस्मैपदपक्षे बिभ्रक्षिता बिभ्रक्षितारो बिभ्रक्षितारः बिभ्रक्षितासि बिभ्रक्षितास्थः बिभ्रक्षितास्था बिभ्रक्षितास्मि बिभ्रक्षितास्वः बिभ्रक्षितास्मः आत्मनेपदपक्षे बिभ्रक्षिता बिभ्रक्षितारो बिभ्रक्षितारः बिभ्रक्षितासे बिभ्रक्षितासाथे बिभ्रक्षिताद्वै बिभ्रक्षिताहे बिभ्रक्षितास्वहे बिभ्रक्षितास्महे लृटि परस्मैपदपक्षे बिभ्रक्षिष्यति बिभ्रक्षिष्यतः बिभ्रक्षिष्यन्ति बिभ्रक्षिष्यसि बिभ्रक्षिष्यथः बिभ्रक्षिष्यथः बिभ्रक्षिष्यामि बिभ्रक्षिष्यावः बिभ्रक्षिष्यामः आत्मनेपदपक्षे बिभ्रक्षिष्यते बिभ्रक्षिष्येते बिभ्रक्षिष्यन्ते बिभ्रक्षिष्यसे बिभ्रक्षिष्येथे बिभ्रक्षिष्यध्वे बिभ्रक्षिष्ये बिभ्रक्षिष्यावहे बिभ्रक्षिष्यामहे ततः लोटि परस्मैपदपक्षे बिभ्रक्षतु बिभ्रक्षतात् बिभ्रक्षतां बिभ्रक्षन्तु बिभ्रक्ष बिभ्रक्षतात् बिभ्रक्षतं बिभ्रक्षता बिभ्रक्षाणि बिभ्रक्षाव बिभ्रक्षाम आत्मनेपदपक्षे बिभ्रक्षतां बिभ्रक्षेतां बिभ्रक्षन्तां बिभ्रक्षस्व बिभ्रक्षेतां बिभ्रक्षध्वं बिभ्रक्षै बिभ्रक्षावहै बिभ्रक्षामहै ततः लङि परस्मैपदपक्षे अबिभ्रक्षत् अबिभ्रक्षताम् अबिभ्रक्षन् अबिभ्रक्षः अबिभ्रक्षतम् अबिभ्रक्षता अबिभ्रक्षम् अबिभ्रक्षाव अबिभ्रक्षाम आत्मनेपदपक्षे अबिभ्रक्षता अबिभ्रक्षेताम् अबिभ्रक्षन्ता अबिभ्रक्षथाः अबिभ्रक्षेताम् अबिभ्रक्षध्वम् अबिभ्रक्षे अबिभ्रक्षावहि अबिभ्रक्षामहि ततः विधिलिङ्गि परस्मैपदपक्षे बिभ्रक्षेत् बिभ्रक्षेतां बिभ्रक्षेयुः बिभ्रक्षेः बिभ्रक्षेतं बिभ्रक्षेता बिभ्रक्षेयं बिभ्रक्षेव बिभ्रक्षेम आत्मनेपदपक्षे बिभ्रक्षेता बिभ्रक्षेयातां बिभ्रक्षेरन् बिभ्रक्षेथाः बिभ्रक्षेयाथां बिभ्रक्षेध्वं बिभ्रक्षेय बिभ्रक्षेवहि बिभ्रक्षेमहि ततः आशीर्लिङ्गि परस्मैपदपक्षे बिभ्रक्षयात् बिभ्रक्षयास्तां बिभ्रक्षयासुः बिभ्रक्षयाः बिभ्रक्षयास्तं बिभ्रक्षयास्ता बिभ्रक्षयासं बिभ्रक्षयास्व बिभ्रक्षयास्म आत्मनेपदपक्षे बिभ्रक्षिशीष्ट बिभ्रक्षिशीष्ट बिभ्रक्षिशीयास्तां बिभ्रक्षिशीरन् बिभ्रक्षिशीष्ठाः बिभ्रक्षिशीयास्थां बिभ्रक्षिशीध्वं बिभ्रक्षिशीय बिभ्रक्षिशीवहि बिभ्रक्षिशीमहि इति आत्मनेपदपक्षे भवन्ति रूपाणि ततः लुङि परस्मैपदपक्षे अबिभ्रक्षीत् अबिभ्रक्षिष्टाम् अबिभ्रक्षिषुः अबिभ्रक्षीः अबिभ्रक्षिष्टम् अबिभ्रक्षिष्टा अबिभ्रक्षिषम् अबिभ्रक्षिष्व अबिभ्रक्षिष्म आत्मनेपदपक्षे अबिभ्रक्षिष्टा अबिभ्रक्षिषाताम् अबिभ्रक्षिषता अबिभ्रक्षिष्ठाः अबिभ्रक्षिषाताम् अबिभ्रक्षिध्वम् अबिभ्रक्षिषि अबिभ्रक्षिष्वहि अबिभ्रक्षिष्महि लृङि परस्मैपदपक्षे अबिभ्रक्षिष्यत् अबिभ्रक्षिष्यताम् अबिभ्रक्षिष्यन् अबिभ्रक्षिष्यः अबिभ्रक्षिष्यतम् अबिभ्रक्षिष्यता अबिभ्रक्षिष्यम् अबिभ्रक्षिष्याव अबिभ्रक्षिष्याम आत्मनेपदपक्षे अबिभ्रक्षिष्यता अबिभ्रक्षिष्येताम् अबिभ्रक्षिष्यन्त अबिभ्रक्षिष्यथाः अबिभ्रक्षिष्येथाम् अबिभ्रक्षिष्यध्वम् अबिभ्रक्षिष्ये अबिभ्रक्षिष्यावहि अबिभ्रक्षिष्यामहि अग्रे कथयति बिभर्क्षति तत्र मूले
अनन्तरं रूपं दत्तं खलु व्याख्याता कथयति इडभावपक्षे रमागमे च रूपम् एवं खलु कथयति तदेवम् इडभावपक्षे रमागम तदभावाभ्यां द्वे रूपे उक्ते इति भावः अस्तु परन्तु अस्माभिस्तु तत्र इडभावपक्षे रमागमपक्षे च रूपाणि वक्तव्यानि सन्ति तत्र बिभर्क्षा बिभ्रक्ष बिभर्क्ष इति भेदः अस्ति बिभ्रक्ष इति रमागमभावपक्षे धातुः उक्तः बिभर्क्ष इति रमागमपक्षे धातुः अस्ति एवं खलु तर्हि तत्र लटि परस्मैपदपक्षे बिभर्क्षति बिभर्क्षतः बिभर्क्षन्ति बिभर्क्षसि बिभर्क्षथः बिभर्क्षथ बिभर्क्षामि बिभर्क्षावः बिभर्क्षामः आत्मनेपदपक्षे बिभर्क्षते बिभर्क्षयते बिभर्क्षन्ते बिभर्क्षसे बिभर्क्षयते बिभर्क्षध्वे बिभर्क्षे बिभर्क्षावहे बिभर्क्षामहे लिटि परस्मैपदपक्षे बिभर्क्षान् चकार बिभर्क्षान् चक्रतुः बिभर्क्षान् चक्रुः बिभर्क्षान् चकर्थ बिभर्क्षान् चक्रतुः बिभर्क्षान् चक्र बिभर्क्षान् चकार बिभर्क्षान् चकर बिभर्क्षान् चक्रुव बिभर्क्षान् चक्रम भुविलिटि बिभर्क्षां बभूव बिभर्क्षां बभूवतुः बिभर्क्षां बभूवुः बिभर्क्षां बभूविध बिभर्क्षां बभूवतुः बिभर्क्षां बभूव बिभर्क्षां बभूव बिभर्क्षां बभूविव बिभर्क्षां बभूविम असिलिटि बिभर्क्षामासा बिभर्क्षामासतुः बिभर्क्षामासुः बिभर्क्षामासिथ बिभर्क्षामासतुः बिभर्क्षामासा बिभर्क्षामासा बिभर्क्षामासिव बिभर्क्षामासिम ततः आत्मनेपदपक्षे बिभर्क्षान् चक्रे बिभर्क्षान् चक्राते बिभर्क्षान् चक्रिरे बिभर्क्षान् चकृषे बिभर्क्षान् चक्राथे बिभर्क्षान् चक्रिड्वे बिभर्क्षान् चक्रे बिभर्क्षान् चक्रिवहे बिभर्क्षान् चक्रिवहे ततः लुटि परस्मैपदपक्षे बिभर्क्षिता बिभर्क्षितारौ बिभर्क्षितारः बिभर्क्षितासि बिभर्क्षितास्थः बिभर्क्षितास्था बिभर्क्षितास्मि बिभर्क्षितास्वः बिभर्क्षितास्मः आत्मनेपदपक्षे बिभर्क्षिता बिभर्क्षितारौ बिभर्क्षितारः बिभर्क्षितासे बिभर्क्षितासाथे बिभर्क्षिताद्वे बिभर्क्षिताहे बिभर्क्षितास्वहे बिभर्क्षितास्महे ततः लृटि परस्मैपदपक्षे बिभर्क्षिष्यति बिभर्क्षिष्यतः बिभर्क्षिष्यन्ति बिभर्क्षिष्यसि बिभर्क्षिष्यथः बिभर्क्षिष्यथ बिभर्क्षिष्यामि बिभर्क्षिष्यावः बिभर्क्षिष्यामः आत्मनेपदपक्षे बिभर्क्षिष्यते बिभर्क्षिष्येते बिभर्क्षिष्यन्ते बिभर्क्षिष्यसे बिभर्क्षिष्येथे बिभर्क्षिष्यध्वे बिभर्क्षिष्ये बिभर्क्षिष्यावहे बिभर्क्षिष्यामहे ततः लोटि परस्मैपदपक्षे बिभर्क्षतु बिभर्क्षतात् बिभर्क्षतां बिभर्क्षन्तु बिभर्क्ष बिभर्क्षतात् बिभर्क्षतं बिभर्क्षत बिभर्क्षाणि बिभर्क्षाव बिभर्क्षाम आत्मनेपदपक्षे बिभर्क्षतां बिभर्क्षेतां बिभर्क्षन्तां बिभर्क्षस्व बिभर्क्षेतां बिभर्क्षध्वं बिभर्क्षै बिभर्क्षावहै बिभर्क्षामहै लङि परस्मैपदपक्षे अबिभर्क्षत् अबिभर्क्षताम् अबिभर्क्षन् अबिभर्क्षः अबिभर्क्षतम् अबिभर्क्षत अबिभर्क्षम् अबिभर्क्षाव अबिभर्क्षाम आत्मनेपदपक्षे अबिभर्क्षत अबिभर्क्षेताम् अबिभर्क्षन्त अबिभर्क्षथाः अबिभर्क्षेताम् अबिभर्क्षध्वम् अबिभर्क्षे अबिभर्क्षावहि अबिभर्क्षामहि विधिलिङ्गे परस्मैपदपक्षे बिभर्क्षेत् बिभर्क्षेतां बिभर्क्षेयुः बिभर्क्षेः बिभर्क्षेतं बिभर्क्षेत बिभर्क्षेयं बिभर्क्षेव बिभर्क्षेम आत्मनेपदपक्षे बिभर्क्षेत बिभर्क्षेतां बिभर्क्षेरन् बिभर्क्षेत बिभर्क्षेयातां बिभर्क्षेरन् बिभर्क्षेथाः बिभर्क्षेयातां बिभर्क्षेध्वं बिभर्क्षेय बिभर्क्षेवहि बिभर्क्षेमहि आशीर्लिङ्गे परस्मैपदपक्षे बिभर्क्षयात् बिभर्क्षयास्तां बिभर्क्षयासुः बिभर्क्षयाः बिभर्क्षयास्तं बिभर्क्षयास्त बिभर्क्षयासं बिभर्क्षयास्व बिभर्क्षयास्म आत्मनेपदपक्षे बिभर्क्षिशीष्ट बिभर्क्षिषीयास्तां बिभर्क्षिषीरन् बिभर्क्षिषीष्ठाः बिभर्क्षिषीयास्तां बिभर्क्षिषीढ्वं बिभर्क्षिषीय बिभर्क्षिषीवहि बिभर्क्षिषीमहि लुङि परस्मैपदपक्षे अबिभर्क्षीत् अबिभर्क्षिष्टाम् अबिभर्क्षिषुः अबिभर्क्षीः अबिभर्क्षिष्टम् अबिभर्क्षिष्ट अबिभर्क्षिषम् अबिभर्क्षिष्व अबिभर्क्षिष्म आत्मनेपदपक्षे
अविभर्क्षिष्टा अविभर्क्षिषाताम् अविभर्क्षिषत अविभर्क्षिष्ठाः अविभर्क्षिषाताम् अविभर्क्षिष्वम् अविभर्क्षिषि अविभर्क्षिष्वहि अविभर्क्षिष्महि लृङि परस्मैपदपक्षे अविभर्क्षिष्यत् अविभर्क्षिष्यताम् अविभर्क्षिष्यन् अविभर्क्षिष्यः अविभर्क्षिष्यतम् अविभर्क्षिष्यत अविभर्क्षिष्यम् अविभर्क्षिष्याव अविभर्क्षिष्याम आत्मनेपदपक्षे अविभर्क्षिष्यता अविभर्क्षिष्येताम् अविभर्क्षिष्यन्त अविभर्क्षिष्यथाः अविभर्क्षिष्येथाम् अविभर्क्षिष्यध्वम् अविभर्क्षिष्ये अविभर्क्षिष्यावहि अविभर्क्षिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे सनिमन्तर्धभ्रश्च दम्भ इति धातुः वर्तते। दम्भु तद्विषये अग्रे सूत्रम् उच्यते, तत्र विशेषः वक्ष्यते। अद्यतनपाठे तावत् अत्र एतावानेव विशेषः अस्माभिः उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरः हृदयं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते सन्प्रकरणस्यास्य अस्माकं क्रमे एषः अष्टमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।